सप्तमं सरस्वती अष्टोत्तरम् ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजायै नमः ॐ पुस्तकहस्तायै नमः ॐ ज्ञानमुद्रायै नमः ॐ रमायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापादकनासिन्यै नमः ॐ महाश्रयायै नमः ॐ मालिन्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्साहाय नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ॐ महाकाळ्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ सीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रलेखाविभूषिताय नमः ॐ महाफलायै नमः ॐ सावित्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ भोगदायै नमः ॐ गोविन्दायै नमः ॐ भारत्यै नमः ॐ भामायै नमः ॐ गोमत्यै नमः ॐ जटिलाय नमः ॐ विन्ध्यवासाय नमः ॐ चण्डिकाय नमः ॐ सुभद्राय नमः ॐ सुरपूजिताय नमः ॐ विनिद्राय नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्मज्ञानैकसाधनायै नमः ॐ सौदामिन्यै नमः ॐ सुधामूर्तय नमः ॐ सुवीणायै नमः ॐ ॐ नमः ॐ विद्यारूपाय नमः ॐ ब्रह्मजायायै नमः ॐ विशालायै नमः ॐ पद्मलोचनायै नमः ॐ शुम्भासुरप्रमथिन्यै नमः ॐ धूम्रलोचनमर्दिन्ये नमः ॐ सर्वात्मिकायै नमः ॐ त्रयीमूर्त्यै नमः ॐ शुभदायै नमः ॐ शास्त्ररूपिण्यै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृताय नमः ॐ रक्तबीजनिहन्त्र्यै नमः ॐ चामुण्डायै नमः ॐ मुण्डकाम्बिकायै नमः ॐ कालरात्र्यै नमः ॐ प्रहरणायै नमः ॐ कलाधारायै नमः ॐ निरञ्जनायै नमः ॐ वरारोहायै नमः ॐ वाग्देव्यै नमः ॐ वाराह्यै नमः ॐ वारिजासनायै नमः ॐ चित्राम्बरायै नमः ॐ चित्रगन्धायै नमः ॐ चित्रमाल्यविभूषिताय नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ विन्ध्याय नमः ॐ रूपसौभाग्यदायिन्यै नमः ॐ श्वेतासनायै नमः ॐ रक्तमध्यायै नमः ॐ द्विभुजायै नमः ॐ सुरपूजितायै नमः ॐ निरञ्जनायै नमः ॐ ीलजङ्घाय नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुरारणसाम्राज्ञै नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः ॐ हंसासनायै नमः ॐ महाविद्यायै नमः ॐ मन्त्रविद्याय नमः ॐ सरस्वत्यै नमः ॐ विद्यायै नमः ॐ विद्या विद्या ज्ञानैकतत्परायै नमः इति श्री सरस्वती अष्टोत्तरं सम्पूर्णम्